ॐ नमो भगवते वासुदेवाय। अष्टमस्कन्धः अथ चतुर्विंशोऽध्यायः। राजोवाच भगवन् श्रोतुमिच्छामि हरेरद्भुतकर्मणः अवतारकथामाद्यां मायामत्स्यविडम्बनं यदर्थमदधाद्रूपं मात्स्यं लोकजुगुप्सितं तमः प्रकृतिदुर्मर्शं करमग्रस्त इवेश्वरः। एतन्नो भगवन् सर्वं यथावद्वक्तुमर्हसि उत्तमश्लोकचरितं सर्वलोकसुखावहं। सूत उवाच इत्युक्तो विष्णुरातेन भगवान् बादरायणिः उवाच चरितं विष्णोर्मत्स्यरूपेण यत्कृतं। श्रीशुक उवाच गोविप्रसुरसाधूनां छन्दसामपि चेश्वरः रक्षामिच्छंस्तनूर्धत्ते धर्मस्यार्थस्य चैव हि। उच्चावचेषु भूतेषु चरन् वायुरिवेश्वरः नोच्चावचत्वं भजते निर्गुणत्वाद्धियो गुणैः। आसीदतीतकल्पान्तो ब्राह्मो नैमित्तिको लयः समुद्रोपप्लुतास्तत्र लोका भूरादयो नृप। कालेनागतनिद्रस्य धातुः शिशैशोर्बली मुखतो निःसृतान् वेदान् हयग्रीवोऽन्तिके हरत्। ज्ञात्वा तद्दानवेन्द्रस्य हयग्रीवस्य चेष्टितं दधार सफरीरूपं भगवान् हरिरीश्वरः। तत्र राजऋषिः कश्चिन् नाम्ना सत्यव्रतो महान् नारायणपरो तप्यत् तपः सलिलासनः। योऽसावस्मिन् महाकल्पे तनयः स विवस्वतः श्राद्धदेव इति ख्यातो मनुत्वे हरिणार्पितः। एकदा कृतमालायां कुर्वतो जलतर्पणं तस्याञ्जल्युदके काचित् छपर्येकाभ्यपद्यत। सत्यव्रतोऽञ्जलिगतां सहतोयेन भारत उत्ससर्ज नदीतोये सफरीं द्रविडेश्वरः। तमाह सातिकरुणं महाकारुणिकं नृपं यादोभ्यो ज्ञातिघातिभ्यो दीनां मां दीनवत्सल। कथं विसृजसे राजन् भीतामस्मिन् सरिज्जले। तमात्मनोऽनुग्रहार्थं प्रीत्या मत्स्यवपुर्धरम् अजानन् रक्षणार्थाय सफर्याः स मनो दधे। तस्यादीनतरं वाक्यमाश्रुत्य स महीपतिः कलशाप्सु निधायैनां दयालुर्निन्य आश्रमम्। सा तु तत्रैकरात्रेण वर्धमाना कमण्डलौ अलब्ध्वात्मावकाशं वा इदमाह महीपतिं। नाहं कमण्डलावस्मिन् कृच्छ्रं वस्तुमिहोत्सहे कल्पयौकः सुविपुलं यत्राहं निवसे सुखम्। स एनां तत आदाय न्यधादौ दञ्चनोदके तत्र क्षिप्ता मुहूर्तेन हस्तत्रयमवर्धत। नम एतदलं राजन् सुखं वस्तुमुदञ्चनं पृथुदेहि पदं मह्यं यत्त्वाहं शरणं गता। तत आदाय सा राज्ञा क्षिप्ता राजन् सरोवरे तदा वृत्त्यात्मना सोऽयं महामीनोऽन्ववर्धत। नैतन्मे स्वस्तये राजन् नुदकं सलिलौकसः
निधेहि रक्षायोगेन हृदे मामविदासिनि। इत्युक्तः सोऽनयन्मत्स्यं तत्र तत्राविदासिनि। जलाशये संमितं तं समुद्रे प्राक्षिपज्झसं। क्षिप्यमाणस्तमाहेद मिह मां मकरादयः। अदन्त्यतिबला वीर मां नेहोत्स्रष्टुमर्हसि। एवं विमोहितस्तेन वदता वल्गुभारतीं। तमाह को भवानस्मान् मत्स्यरूपेण मोहयन्। नैवं वीर्यो जलचरो दृष्टोऽस्माभिः श्रुतोऽपि च। यो भवान् योजनशत मह्ना बिभ्यानशेषरः। नूनं त्वं भगवान् साक्षात् धरिर्नारायणो व्ययः। अनुग्रहाय भूतानां धत्से रूपं जलौकसां। नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर। भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो। सर्वे लीलावतारास्ते भूतानां भूतिहेतवः। ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं। न तेरविन्दाक्षपदोपसर्पणं मृषा भवेत् सर्वसुहृत्प्रियात्मनः। यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हि नः। श्रीशुक उवाच इति ब्रुवाणं नृपतिं जगत्पतिः। सत्यव्रतं मत्स्यवपुर्युगक्षये। विहर्तु कामः प्रलयार्णवे ब्रवीत्। चिकीर्षुरेकान्तजनप्रियः प्रियम्। श्रीभगवानुवाच सप्तमेऽद्यतनादूर्ध्व महन्येतदरिन्दम। निमङ्क्षत्यप्ययाम्भोधौ त्रैलोक्यं भूर्भुवादिकं। त्रिलोक्यां लीयमानायां संवर्ताम्भसि वै तदा। उपस्थास्यति नौः काचित् विशाला त्वां मयीरिता। त्वं तावदोषधीः सर्वा बीजान्युच्चावचानि च। सप्तर्षिभिः परिवृतः सर्वसत्त्वोपबृंहितः। आरुह्य बृहतीं नावं विचरिष्यस्य विक्लवः। एकार्णवे निरालोके ऋषीणामेव वर्चसा। दोधूयमानां तां नावं समीरेण बलीयसा। उपस्थितस्य मे शृङ्गे निबध्नीः महाहिना। अहं त्वां ऋषिभिः साकं सह नावमुदन्वति। विकर्षन् विचरिष्यामि यावद्ब्राह्मी निशा प्रभो। मदीयं महिमानं च परं ब्रह्मेति शब्दितं। वेत्स्यनुगृहीतं मे सम्प्रश्नैर्विवृतं हृदि। इत्थमादिश्य राजानं हरिरन्तरधीयत। सोऽन्ववैक्षत तं कालं यं ऋषिकेश आदिशत्। आस्तीर्यदर्भान् प्राक्कूलान् राजर्षिः प्रागुदङ्मुखः। निशसाद हरेः पादौ चिन्तयन् मत्स्यरूपिणः। ततः समुद्र उद्वेलः सर्वतः प्लावयन् महीं। वर्धमानो महामेघैर्वर्षद्भिः समदृश्यत। ध्यायन् भगवदादेशं ददृशे नावमागतां। तामारुरोह विप्रेन्द्रैरादायौषधिविरुधः। तमूचुर्मुनयः प्रीता राजन् ध्यायस्व केशवम्। स वै नः सङ्कटादशमा
दविता संविधास्यति। सोऽनुध्यातस्ततो राज्ञा प्रादुरासीन्महार्णवे एकशृङ्गधरो मत्स्यो हैमो नियुतयोजनः निबध्य नावं तच्छृङ्गे यथोक्तो हरिणा पुरा वरत्रेणाहिना तुष्टावमधुसूदनम्। राजोवाच अनाद्यविद्योपहतात्मसंविदस्तन्मूलसंसारपरिश्रमातुराः यदेच्छयेहोपसृतायमाप्नुयुर्विमुक्तिदो नः परमो गुरुर्भवान्। जनो बुधोऽयं निजकर्मबन्धनः सुखेच्छया कर्म समीहते सुखं यत्सेवया तां विधुनोत्यसन्मतिं ग्रन्थिं सभिन्द्याद्हृदयं स नो गुरुः। यत्सेवयाग्नेरिव रुद्ररोदनं पुमान् विजह्यान्मलमात्मनस्तमः भजेत वर्णं निजमेष सोऽव्ययो भूयात् स ईशः परमो गुरोर्गुरुः। न यत्प्रसादायुतभागलेश मन्ये च देवा गुरवो जनाः स्वयं कर्तुं समेताः प्रभवन्ति पुंसस्तमीश्वरं त्वां शरणं प्रपद्ये। अचक्षुरन्धस्य यथा ग्रणीः कृतस्तथा जनस्य विदुषो बुधो गुरुः त्वमर्कदृक् सर्वदृशां समीक्षणो भृतो गुरुर्नः स्वगतिं बुभुत्सताम्। जनो जनस्यादिशते सतीं मतिं यया प्रपद्येत दुरत्ययं तमः त्वं त्वव्ययं ज्ञानममोघमञ्जसा प्रपद्यते येन जनो निजं पदम्। त्वं सर्वलोकस्य सुहृत्प्रियेश्वरो ह्यात्मा गुरुर्ज्ञानमभीष्टसिद्धिः तथापि लोको न भवन्तमन्धधीर्जानाति सन्तं हृदि बद्धकामः। तं त्वामहं देववरं वरेण्यं प्रपद्य ईशं प्रतिबोधनाय छिन्ध्यर्थदीपैर्भगवन् वचोभिर्ग्रन्थीन् हृदयान् विवृणुष्व मूकः। श्रीशुक उवाच इत्युक्तवन्तं नृपतिं भगवानादिपुरुषः मत्स्यरूपी महाम्भोधौ विहरंस्तत्त्वमब्रवीत्। पुराणसंहितां दिव्यां सांख्ययोगक्रियावतीं सत्यव्रतस्य राजर्षे रात्मगुह्यमशेषतः अश्रौषीदृशिभिः साकमात्मतत्त्वमसंशयं नाभ्यासीनो भगवता प्रोक्तं ब्रह्म सनातनम्। अतीतप्रलयापाय उत्थिताय सवेधसे हत्वासुरं हयग्रीवं वेदान् प्रत्याहरद्धरिः। स तु सत्यव्रतो राजा ज्ञानविज्ञानसंयुतः विष्णोः प्रसादात् कल्पेऽस्मिन् नासीद्वैवस्वतो मनुः। सत्यव्रतस्य राजर्षिर्मायामत्स्यस्य सार्ङ्गिणः संवादं महदाख्यानं श्रुत्वा मुच्येत किल्बिषात्। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्।
प्रलयपयसि धातुः सुप्तशक्तेर्मुखेभ्यः श्रुतिगणमपनीतं प्रत्युपादत्तः त्वा दितिजमकथयद्यो ब्रह्मसत्यव्रतानां तमहमखिलहेतुं जिह्ममेनं नतोऽस्मि। ओम जय जय श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसाहस्र्यां पारमहंस्यां संहितायामष्टमस्कन्धे मत्स्यावतारचरितानुवर्णनं नाम चतुर्विंशोऽध्यायः। श्रीकृष्णार्पणमस्तु। इत्यष्टमः स्कन्धः समाप्तः। हरिः ओम तत्सत्।